नमस्ते अस्तादु धाराणापदाय पुष्करे नमो बाहुभ्यां तवदन्महे हरिदेतन्मनो हेतुरस्मान् पुनक्तु विश्वरः अथोदयितु सवारे अस्मन्निदयहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्येभ्यः नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराजद्विषेवते पतीनां पदये नमो नमो वक्रसाय विव्याधुनेन्द्राणां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्येत्ते पदये नमो नमो रुद्राय प्रदामे क्षेत्राणां पदये नमो नमः